मैत्रेय उवाच मनोस्तु शतरूपायान् तिस्रः कन्याश्च जज्ञिरे आकूतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः आकूतिं रुचये प्रादादपि भ्रातृमतीन् नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः प्रजापतिः स भगवान् रुचिस्तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेण समाधिना यस्तयोः पुरुषः साक्षाद्विष्णुर्यज्ञस्वरूपधृक् या स्त्री सा दक्षिणा भूतेरंशभूतानपायिनी आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषम् स्वायम्भुवो मुदा युक्तो रुचिर्जग्राह दक्षिणाम् तां कामयानां भगवानुवाह यजुषां पतिः तुष्टायान्तोषमापन्नो जनयद्वादशात्मजान् तोषः प्रतोषः सन्तोषो भद्रः शान्तिरिडस्पतिः इन्द्रः कविर्भुवः स्वाहः सुदेवो रोचनो द्विषट् तुषिता नाम ते देवा आसन् स्वायम्भुवान्तरे मरीचिमिश्रा ऋषयो यज्ञः सुरगणेश्वरः प्रियव्रतोत्तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनप्तॄणामनुवृत्तं तदन्तरम् देवहूतिमदात्तातकर्दमायात्मजां मनुः तत्सम्बन्धिश्रुतप्रायं भवता गदतो मम दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गस्त्रिलोक्यां विततो महान् याः कर्दमसुताः प्रोक्ता नवब्रह्मर्षिपत्नयः तासां प्रसूतिप्रसरं प्रोच्यमानन्निबोध मे पत्नी मरीचेस्तु कलासुषुवे कर्दमात्मजा कश्यपं पूर्णिमानं च ययोरापूरितं जगत् पूर्णिमासूतविरजं विश्वगां च परन्तप देवकुल्या हरेः पादशौचाद्याभूत्सरिद्दिवः अनसूया तथैवात्रेर्जज्ञे पुत्रानकल्मषान् दत्तन्दुर्वाससं सोममात्मेष ब्रह्मसम्भवान् विदुर उवाच अत्रेर्गृहे सुरश्रेष्ठा स्थित्यन्तोत्पत्तिहेतवः किं स्विच्चिकीर्षवो जाता एतदाख्याहि मे गुरो मैत्रेय उवाच ब्रह्मणा चोदितः सृष्टावत्रिर्ब्रह्मविदां वरः सह पत्न्या ययौ रुक्षं कुलाद्रिं तपसि स्थितः तस्मिन् प्रसूनस्तबकपलाशाशोककानने वार्भिस्रवद्भिरुद्घुष्टे निर्विन्ध्यायाः समन्ततः प्राणायामेन संयम्य मनोर्वर्षशतं मुनिः अतिष्ठदेकपादेन निर्द्वन्द्वो निलभो जनः शरणन्तं प्रपद्येऽहं य एव जगदीश्वरः प्रजामात्मसमां मह्यं प्रयच्छत्विति चिन्तयन् तप्यमानं त्रिभुवनं प्राणायामैधिताग्निना निर्गतेन मुनेर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः अप्सरो मुनिगन्धर्वसिद्धविद्याधरो रगैः वितायमानयशसो मुदाश्रमपदं ययुः तत्प्रादुर्भावसंयोगविद्योतितमना मुनिः उत्तिष्ठन्नेकपादेन ददृशे विबुधर्षभान् प्रणम्य दण्डवद्भूमावुपतस्थेर्हणाञ्जलिः वृषहंससुपर्णस्थान् स्वैश्चिह्नैश्च चिह्नितान् कृपावलोकेन लसद्वदनेनोपलम्भितान् तच्छोचिषा प्रतिहते निमील्य मुनिरक्षिणी चेतस्तत्प्रवणं युञ्जन्नस्तावीत् संहताञ्जलिः श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः अत्रिरुवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुगुणं प्रगृहीतदेहाः हे ब्रह्मविष्णुगिरिशाः प्रणतोऽस्म्यहं वस्तेभ्यः क एव भवतां म इहोपहूतः
एको मयेह भगवान् विबुधप्रधानश्चित्तीकृतः प्रजननाय कथन्नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि दूरा ब्रूत प्रसीदत महानतिविस्मयो मे। मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्रयस्ते विबुधर्षभाः प्रत्यूचुष्लक्ष्णया वाचा प्रहसन्तो मुनिं प्रभो। देवाऊचुः यथा कृतस्ते सङ्कल्पो भाव्यन्तेनैव नान्यथा तत्सङ्कल्पस्य ते ब्रह्मन् यद्वैध्यायसि ते वयम् अथास्मदंशभूतास्ते आत्मजालोकविश्रुताः भवितारोऽङ्गभद्रन्ते वितरिष्यन्ति ते यशः। एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वराः सभाजितास्तयोः सम्यग् दम्पत्योर्मिषतोस्ततः। सोमो भूद्ब्रह्मणोऽंशेन दत्तो विष्णोस्तु योगवित् दुर्वासाः शङ्करस्यांशः निबोधाङ्गिरसः प्रजाः। श्रद्धा त्वङ्गिरसः पत्नी चतस्रो सूतकन्यकाः सिनीवाली कुहूराका चतुर्थ्यनुमतिस्तथा। तत्पुत्रावपरावास्ताङ्ख्यातौ स्वारोचिषान्तरे उचथ्यो भगवान् साक्षात् ब्रह्मिष्ठश्च बृहस्पतिः। पुलस्त्यो जनयत्पत्न्यामगस्त्यं च हविर्भुजि सोऽन्यजन्मनि दभ्रोऽग्निः विश्रवाश्च महातपाः। तस्य यक्षपतिर्देवः कुबेरस्त्विडिबिलासुतः रावणः कुम्भकर्णश्च तथान्यस्यां विभीषणः। पुलहस्य गतिर्भार्या त्रीनसूतसती सुतान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते। क्रतोरपि क्रिया भार्या वालखिल्यानसूयत ऋषीन् 60 ज्वलतो ब्रह्मतेजसा। ऊर्जायाञ्जज्ञिरे पुत्रा वसिष्ठस्य परन्तप चित्रकेतुप्रधानास्ते 7 ब्रह्मर्षयो मलाः। चित्रकेतुः सुरोचिश्च विरजो मित्र एव च उल्बणो वसुभृद्यानोद्युमान् शक्त्यादयो परे। शान्तिस्त्वथर्वणः पत्नी लेभे पुत्रं धृतव्रतम् दध्यञ्चमश्वशिरसं भृगोर्वंशं निबोध मे। भृगुः ख्यात्यां महाभागः पत्न्यां पुत्रानजीजनत् धातारं च विधातारं श्रियं च भगवत्प्रियाम्। आयतिं नियतिं चैव सुते मेरुस्तयोरदात् ताभ्यान्तयोरभवतां मृकण्डुः प्राण एव च। मार्कण्डेयो मृकण्डोऽस्तु प्राणाद्वेदशिरा मुनिः कविश्च भार्गवो यस्य भगवानुशनाः सुतः। सर्वे ते मुनयः क्षत्तर्लोकान् सर्गैरभावयन् येष कर्दमदौहित्रसन्तानः कथितस्तव। शृण्वतः श्रद्धधानस्य सद्यः पापहरः परः प्रसूतिं मानवीं दक्ष उपयेमे ह्यजात्मजः। तस्यां ससर्ज दुहितृ 16 त्रयोदशादाद्धर्माय तथैकामग्नये विभुः। पितृभ्य एकां युक्तेभ्यो भवायैकां भवच्छिदे। श्रद्धा मैत्री दया शान्तिस्तुष्टिः पुष्टिः क्रियोन्नतिः। बुद्धिर्मेधा तितिक्षा ह्रीर्मूर्तिर्धर्मस्य पत्नयः। श्रद्धासूतशुभं मैत्री प्रसादम् अभयं दया। शान्तिः सुखं मुदं तुष्टिस्मयं पुष्टिरसूयत। योगं क्रिया उन्नतिर्दर्पम् अर्थं बुद्धिरसूयत। मेधा स्मृतिं तितिक्षा तु क्षेमं ह्रीः प्रश्रयं सुतम्। मूर्तिः सर्वगुणोत्पत्ति नरनारायणा वृषी। ययोर्जन्मन्यदो विश्वमभ्यनन्दत्सु निर्वृतम्। मनांसि ककुभो वाताः प्रसेदुः सरितोऽग्नयः। दिव्यवाद्यन्ततूर्याणि पेतुः कुसुमवृष्टयः। मुनयस्तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः।
नृत्यन्ति स्म स्त्रियो देव्य आसीत् परममङ्गलम् देवा ब्रह्मादयः सर्वे उपतस्थुरभीष्टवैः देवाऊचुः यो मायया विरचितं निजयात्मनीदङ्खे रूपभेदमिव तत्प्रतिचक्षणाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणाननुमेयतत्त्वः दृश्याददभ्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात भगवन्तावभिष्टुतौ लब्धावलोकैर्ययतुरर्चितौ गन्धमादनम् ताविमौ वै भगवतो हरेरंशाविहागतौ भारव्ययाय च भुवः कृष्णौ यदुकुरुद्वहौ स्वाहाभिमानिनश्चाग्नेरात्मजां स्त्री न जीजनत् पावकं पवमानं च शुचिं च हुतभोजनम् तेभ्योऽग्नयः समभवंश्चत्वारिंशच्च पञ्च च त एवैकोनपञ्चाशत्साकं पितृपितामहैः वैतानिके कर्मणि यन्नामभिर्ब्रह्मवादिभिः आग्नेय्या इष्टयो यज्ञे निरूप्यन्तेऽग्नयस्तु ते अग्निष्वात्ता बर्हिषदः सोम्याः पितर आज्यपाः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वधा तेभ्यो दधारकन्ये द्वे मेनां वैतरणीं स्वधा उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवन् देवमनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशालिनम् पितर्यप्रतिरूपे स्वे भवाया नागसेरुषा अप्रौढे वात्मनात्मानमजहाद्योगसंयुता विदुर उवाच भवे शीलवतां श्रेष्ठे दक्षो दुहितृवत्सलः विद्वेषमकरोत्कस्मादनादृत्यात्मजां सतीं कस्तञ्चराचरगुरुन्निर्वैरं शान्तविग्रहम् आत्मा रामं कथं द्वेष्टि जगतो दैवतं महत् एतदाख्याहि मे ब्रह्मं जामातुः श्वशुरस्य च विद्वेषस्तु यतः प्राणानत्यजद्दुस्त्यजान् सती मैत्रेय उवाच पुरा विश्वसृजां सत्रे समेताः परमर्षयः तथा मरगणाः सर्वे सानुगा मुनयोऽग्नयः तत्र प्रविष्टं मुनयो दृष्ट्वार्कमिव रोचिषा भ्राजमानं वितिमिरं कुर्वन्तं तन्महत्सदः उदतिष्ठन् सदस्यास्ते स्वधिष्ण्येभ्यः सहाग्नयः ऋते विरिञ्चिं शर्वं च तद्भासा क्षिप्तचेतसः सदसस्पतिभिर्दक्षो भगवान् साधु सत्कृतः अजं लोकगुरुन्नत्वा निशसाद तदाज्ञया प्रान्निषण्णं मृडं दृष्ट्वा नामृष्यत्तदनादृतः उवाच वाचं चक्षुर्भ्यामभिवीक्ष्य दहन्निव दक्ष उवाच श्रूयतां ब्रह्मर्षयो मे सहसभ्याः सहाग्नयः साधूनां ब्रुवतो वृत्तन्नाज्ञानान्न च मत्सरात् अयं तु लोकपालानां यशोघ्नो निरपत्रपः सद्भिराचरितः पन्था येन स्तब्धेन दूषितः एष मे शिष्यतां प्राप्तो यन्मे दुहितुरग्रहीत् पाणिं विप्राग्निमुखतः सावित्र्या इव साधुवत् गृहीत्वा मृगशावाक्ष्याः पाणिं मर्कटलोचनः प्रत्युत्थानाभिवादार्हे वाचाप्यकृतनोचितम् लुप्तक्रियायाशु च ये मानिने भिन्नसेतवे अनिच्छन्नप्यदां बालां शूद्रा ये वोषतीङ्गिरम् प्रेतावासेषु घोरेषु घोरैर्भूतगणैर्वृतः अटत्युन्मत्तवन्नग्नो व्युप्तकेशो हसन्रुदन् चिताभस्मकृतस्नानः प्रेतास्थिग्रन्थिभूषणः
शिवापदेशो ह्यशिवो मत्तो मत्तजनप्रियः पतिः प्रमथभूतानां तमो मात्रात्मिकात्मनां तस्मा उन्मादनाथाय नष्टशौचाय दुर्हृदे दत्ता बत मया साध्वी चोदिते परमेष्ठिना। मैत्रेय उवाच विनिन्द्यैवं स गिरिशमप्रतीपमवस्थितम् दक्षो ह्यप उपस्पृश्य क्रुद्धः शप्तुं प्रचक्रमे अयन्तु देवयजन इन्द्रोपेन्द्रादिभिर्भवः यज्ञभागन्न लभतां देवैर्देवगणाधमः निषिध्यमानः स सदस्य मुख्यैर्दक्षो गिरित्राय विसृज्य शापम् तस्माद्विनिष्क्रम्य विवृद्धमन्युर्जगाम कौरव्यनिजन्निकेतनम् विज्ञाय शापं गिरिशानुगाग्रणीर्नन्दीश्वरो रोषकषाय दूषितः दक्षाय शापं विससर्ज दारुणं ये चान्वमोदं स्तदवाच्यतां द्विजाः। नन्दिरुवाच ययेतन्मर्त्यमुद्दिश्य भगवत्यप्रतिद्रुही द्रुह्यत्यज्ञः पृथग् दृष्टिस्तत्त्वतो विमुखो भवेत् गृहेषु कूटधर्मेषु सक्तो ग्राम्यसुखेच्छया कर्मतन्त्रं वितनुताद्वेदवादविपन्नधीः बुद्ध्या पराभिध्यायिन्या विस्मृतात्मगतिः पशुः स्त्रीकामः सोऽस्तु नितरां दक्षो बस्तमुखोचिरात् विद्या बुद्धिरविद्यायां कर्ममय्यामसावजः संसरन्त्विह ये चामुमनुशर्वावमानिनम् गिरेः सुतायाः पुष्पिण्या मधुगन्धेन भूरिणा मथ्ना चोन्मथितात्मानः सम्मुह्यन्तु हरद्विषः सर्वभक्षाद्विजावृत्यै धृतविद्यातपोव्रताः वित्तदेहेन्द्रियारामा याचका विचरन्त्विह तस्यैवं वदतः शापं श्रुत्वा द्विजकुलाय वै भृगुः प्रत्यसृजच्छापं ब्रह्मदण्डं दुरत्ययम्। भृगुरुवाच भवव्रतधरा ये च य एतान् समनुव्रताः पाखण्डिनस्ते भवन्तु सच्छास्त्रपरिपन्थिनः नष्टशौचा मूढधियो जटाभस्मास्थिधारिणः विशन्तु शिवदीक्षायां यत्र दैवं सुरासवम् ब्रह्म च ब्राह्मणाश्चैव ये यूयं परिनिन्दथ सेतुं विधारणं पुंसामतः पाखण्डमाश्रिताः एष एव हि लोकानां शिवः पन्थाः सनातनः यं पूर्वे चानुसन्तस्थुर्यत्प्रमाणं जनार्दनः तद्ब्रह्म परमं शुद्धं सतां वर्त्म सनातनम् विगर्ह्य यातपाखण्डं दैवं वो भूतराट् सदा। मैत्रेय उवाच तस्यैवं वदतः शापं भृगोः स भगवान् भवः निश्चक्राम ततः किञ्चिद्विमना इव सानुगः तेऽपि विश्वसृजः सत्रं सहस्रपरिवत्सरान् संविधाय महेश्वासा यत्रेज्यऋषभो हरिः आप्लुत्यावभृतं यत्र गङ्गा यमुनयान्विता विरजेनात्मना सर्वे स्वं स्वं धाम ययुस्ततः। मैत्रेय उवाच सदा विद्विषतोरेवं कालो विवदमानयोः जामातुश्वशुरस्यापि सुमहानतिचक्रमे यदाभिषिक्तो दक्षस्तु ब्रह्मणा परमेष्ठिना प्रजापतीनां सर्वेषामाधिपत्ये स्मयोऽभवत् इष्ट्वा स वाजपेयेन ब्रह्मिष्ठो भूय एव च बृहस्पतिसवन्नाम समारेभे क्रतूत्तमम् तस्मिन् ब्रह्मर्षयः सर्वे देवर्षिपितृदेवताः आसन् कृतस्वस्त्ययनास्तत्पत्न्यश्च स भर्तृकाः तदुपश्रुत्य नभसिखेचराणां प्रजल्पताम् सती दाक्षायणी देवी पितुर्यज्ञमहोत्सवम् व्रजतीः सर्वतो दिग्भ्य उपदेववरस्त्रियः
विमानयाना सप्रेष्ठा निष्ककण्ठ्यः सुवाससः दृष्ट्वा स्वनिलयाभ्यासे लोलाक्षीर्मृष्टकुण्डलाः पतिं भूतपतिं देवमौत्सुक्यादभ्यभाषत सती उवाच प्रजापतेस्ते श्वशुरस्य साम्प्रतन्निर्यापितो यज्ञमहोत्सवः किल वयं च तत्राभिसरामवामते यद्यर्थितामी विबुधा व्रजन्ति तस्मिन् भगिन्यो मम भर्तृभिः स्वकैर्ध्रुवं गमिष्यन्ति सुहृद्दिदृक्षवः अहं च तस्मिन् भवताभिकामये सहोपनीतं परिबर्हमर्हितुम् तत्र श्वश्रूर्मे ननु भर्तृसंमिता मातृश्वश्रूः क्लिन्नधियं च मातरम् द्रक्ष्ये चिरोत्कण्ठमनामहर्षिभिरुन्नीयमानं च मृडाध्वरध्वजम् त्वय्येतदाश्चर्यमनात्ममायया विनिर्मितं भाति गुणत्रयात्मकम् अथाप्यहं योषिततत्त्वविच्यते दीनादिदृक्षे भव मे भवक्षितिम् पश्य प्रयान्तीश्च भवान्ययोषितस्वलङ्कृताः कान्तसखावरूथशः यासां व्रजद्भिः शितिकण्ठमण्डितन्नभो विमानैः कलहंसपाण्डुभिः कथं सुतायाः पितृगेहकौतुकं निशम्य देहः सुरवर्यनेङ्गते अनाहुता अप्यभियान्ति सौहृदाद्भर्तुर्गुरोर्देहकृतश्च केतनम् तन्मे प्रसीदेदममर्त्यवाञ्छितं कर्तुं भवान् कारुणिको बतार्हसि त्वयापि पूर्णोऽयमदभ्रचक्षुषा निरूपितोऽतो नुगृहाण याचितः ऋषिरुवाच एवं गिरित्रः प्रिययाभिभाषितः प्रत्यभ्यधत्तप्रहसन्सुरप्रियः संस्मारितो मर्मभिदः कुवागिशून्यानाहको विश्वसृजां समक्षतः शम्भुरुवाच त्वयोदितं शोभनमेव शोभने अनाहुता अप्यभियान्ति बन्धुषु ते यद्यनुत्पादितदोषदृष्टयो बलीयसानात्ममदेन मन्युना विद्यातपो वित्तवपुर्वयः कुलैः सतां गुणैः षड्भिरसत्तमा मदैः स्मृतौ हतायामभिमानदुर्दशस्तप्ता न पश्यन्ति हि धाम भूयसाम् नैतादृशानां स्वजनव्यपेक्षया गृहान् प्रतीयादनवस्थितात्मनाम् येभ्यागतान् वक्रधियाभिचक्षते आरोपितभ्रूभिरमर्षणाक्षिभिः तथारिभिर्न प्रधने शिलीमुखैः शेतेर्दिताङ्गो हृदयेन दूयता स्वानां यथा वक्रधियान् दुरुक्तिभिर्दिवानिशन्तप्यतिमर्मताडितः व्यक्तं त्वमुत्कृष्टगतेः प्रजापतेः प्रियात्मजानामसि शुभ्रुसम्मता अथापि मानन्न पितुः प्रपत्स्यसे मदाश्रयात् कः परितप्यते यतः तातप्यमानेन हृदातुरेन्द्रियः समृद्धिभिः पूरुषबुद्धिसाक्षिणाम् अकल्पयेषामधिरोढुमञ्जसा पदं परं द्वेष्टि यथासुरा हरिम् प्रत्युद्गमप्रश्रयणाभिवादनं विधीयते साधुमिथः सुमध्यमे प्राज्ञैः परस्मै पुरुषाय चेतसा गुहाशयायैव न देहमानिने सत्वं विशुद्धं वसुदेवशब्दितं यदीयते तत्र पुमानपावृतः सत्वं च यस्मिन् भगवान् वासुदेवो त्वधोक्षजो मे मनसा विधीयते त्वया निरीक्ष्यो न पितापि देहकृद्दक्षो मम द्विट्तदनुव्रताश्च ये यो विश्वसृग्यज्ञगतं वरोरुमामनागसन् दुर्वचसा करोत्तिरः यदि व्रजिष्यस्यति हायमद्वचो भद्रं भवत्या न ततो भविष्यति सम्भावितस्य स्वजनात् पराभवो यदा स सद्यो मरणाय कल्पते मैत्रेय उवाच एतावदुक्त्वा विररामशङ्करः पत्न्यङ्गनाशं ह्युभयत्र चिन्तयन् सुहृद्दिदृक्षुः परिशङ्किता भवान्निष्क्रामति निर्विशति द्विधा च सा सुहृद्दिदृक्षा प्रतिघातदुर्मना स्नेहाद्रुदन्त्यश्रुकलातिविह्वला भवं भवान्यप्रतिपूरुषं रुषा प्रधक्ष्यति वैक्षतजातवेपथुः ततो विनिश्वस्य सती विहाय तं शोकेन रोषेण च दूयता हृदा
पित्रोरगात् स्त्रैणविमूढधीर्गृहान् प्रेम्णात्मनो योर्धमरासतप्रियः तामन्वगच्छन् द्रुतविक्रमां सतीमेकान् त्रिनेत्रानुचराः सहस्रशः सपार्षदमुख्या मणिमन्मदादयः पुरो वृषेन्द्रास्तरसा गतव्यथाः तां सारिकामण्डुकदर्पणाम्बुजैः श्वेतातपत्रव्यजनस्रगादिभिः गीतायनैर्दुन्दुभिशङ्खवेणुभिर्वृषेन्द्रमारोप्य विलम्बिताययुः आब्रह्मघोषोर्जितयज्ञवैशसं विप्रर्षिजुष्टं विबुधैश्च सर्वशः मृद्दार्वयः काञ्चनदर्भचर्मभिर्निसृष्टभाण्डं व्यजनं समाविशत् तामागतान् तत्र न कश्चनाद्रियद्विमानितां यज्ञकृतो भयाज्जनः ऋते स्वसारो जननीं च सादराः प्रेमाश्रुकण्ठ्यः परिसस्वजुर्मुदा सौन्दर्यसम्प्रश्नसमर्थवार्तया मात्रा च मातृष्वसुरभिश्च सादरम् दत्तां सपर्यां वरमासनं च सा नादत्तपित्रा प्रतिनन्दिता सती अरुद्रभागन्तमवेक्ष्य चाध्वरं पित्रा च देवे कृतहेलनं विभौ अनादृता यज्ञसदस्यधीश्वरी चुकोपलोकानिव धक्ष्यतीरुषा जगर्हसामर्षविपन्नया गिरा शिवद्विषन् धूमपथश्रमस्मयम् स्वतेजसा भूतगणान् समुत्थितान् निगृह्य देवी जगतोऽभिशृण्वतः देव्युवाच न यस्य लोकेऽस्त्यतिशायनः प्रियस्तथा प्रियो देहभृतां प्रियात्मनः तस्मिन् समस्तात्मनि मुक्तवैरके ऋते भवन्तं कतमः प्रतीपकः दोषान् परेषां हि गुणेष्वसाधवो गृह्णन्ति केचिन्न भवादृशा द्विजाः गुणाश्च फल्गून् बहुलीकरिष्णवो महत्तमास्तेष्वविदद्भवानघम् नाश्चर्यमेतद्यदसत्सु सर्वदा महद्विनिन्दा कुणपात्मवादिषु शेर्ष्या महापूरुषपादपांसुभिर्निरस्ततेजस्सु तदेव शोभनम् यद्व्यक्षरन्नाम गिरेरितं नृणां सकृत्प्रसङ्गादघमाशु हन्ति तत् पवित्रकीर्तिं तमलङ्घ्य शासनं भवानहो द्वेष्टि शिवं शिवेतरः यत्पादपद्मं महतां मनोलिभिर्निषेवितं ब्रह्मरसासवार्थिभिः लोकस्य यद्वर्षति चाशिषोऽर्थिनः तस्मै भवान् द्रुह्यति विश्वबन्धवे किं वा शिवाख्यमशिवन्न विदुस्त्वदन्ये ब्रह्मादयस्तमवकीर्य जटाश्मशाने तन्माल्यभस्मर्कपाल्यवसत्पिशाचैर्ये मूर्धभिर्दधति तच्चरणावसृष्टम् कर्णोऽपि धाय निर्याद्यदकल्प ईशे धर्मावितर्य घृणिभिर्नृभिरस्यमाने छिन्द्यात् प्रसह्य रुषतीमसतां प्रभुश्चेज्जिह्वामसूनपि ततो विसृजेत् स धर्मः अतस्तवोत्पन्नमिदं कलेवरन्न धारयिष्ये शितिकण्ठगर्हिणः जग्धस्य मोहाद्धिविशुद्धिमन्धसो जुगुप्सितस्योद्धरणं प्रचक्षते न वेदवादानुवर्तते मतिस्व एव लोके रमतो महामुनेः यथा गतिर्देवमनुष्ययोः पृथक् स्व एव धर्मेण परं क्षिपेत् स्थितः कर्म प्रवृत्तं च निवृत्तमप्युत वेदे विविच्यो भयलिङ्गमाश्रितम् विरोधि तद्यौगपदेककर्तरिद्वयं यथा ब्रह्मणि कर्म नर्च्छति मा वः पदव्यः पितरस्मदास्थिता या यज्ञशालासनधूमवर्त्मनाम् कदन्न तृप्तैरसुभृद्भिरीडिता अव्यक्तलिङ्गा अवधूतसेविताः एतेन देहेन हरे कृतागसो देहोद्भवेनालमलं कुजन्मना व्रीडा ममाभूत् कुजनप्रसङ्गतस्तज्जन्मधिग्यन्महतामवद्यकृत् गोत्रं त्वदीयं भगवान् वृषध्वजो दाक्षायणीत्याह यदा सुदुर्मनाः व्यपेतनर्मस्मितमाशुतावदुत्स्रक्ष्य एतत्कुणपं त्वदङ्गजम् मैत्रेय उवाच इत्यध्वरे दक्षमनूद्य शत्रुहङ्क्षितावुदीचीन्निशसादशान्तवाक् स्पृष्ट्वा जलं पीतदुकूलसंवृता निमील्य दृग्योगपथं समाविशत्
कृत्वा समानावनिलौ जितासना सोदानमुत्थाप्य च नाभिचक्रतः शनैर्हृदि स्थाप्य धियो रसि स्थितं कण्ठाद्भ्रुवोर्मध्यमनिन्दितानयत् एवं स्वदेहं महतां महीयसा मुहुः समारोपितमङ्कमादरात् जिहासती दक्षरुषा मनस्विनी दधारगात्रेष्वनिलाग्निधारणम् ततः स्वभर्तुश्चरणाम्बुजासवं जगद्गुरोश्चिन्तयती न चापरम् ददर्श देहे हतकल्मषा सती सद्यः प्रज्ज्वालसमाधिजाग्निना तत्पश्यताङ्खे भुवि चाद्भुतं महद्हाहेति वादः सुमहानजायत हन्तप्रिया देवतमस्य देवी जहावसून् केन सती प्रकोपिता अहो त्वनात्म्यं महदस्य पश्यत प्रजापतेर्यस्य चराचराः प्रजाः जहावसून् यद्विमतात्मजा सती मनस्विनी मानमभीक्ष्णमर्हति सोऽयं दुर्मर्षहृदयो ब्रह्मबन्धुर्लोकेऽपकीर्तिं महतीमवाप्स्यति यदङ्गजां स्वां पुरुषद्विडुद्यतान्न प्रत्यषेधन्मृतये पराधतः दक्षस्तु दृष्ट्वा दुहितुः स्वनिमित्तं विनाशनम् बह्वतप्यतघोरेण मया साधु कृतं बत धिङ्मामविजितात्मानं निर्गुणं निरपत्रपम् योऽहं स्वीकृत्य मृतकं व्यर्थमेनो महीयसी वदत्येवमजे सत्या दृष्ट्वा सुत्यागमद्भुतम् दक्षं सुपार्षदाहन्तु मुदतिष्ठन्नुदायुधाः तेषामापततां वेगं निशाम्य भगवान् भृगुः यज्ञघ्नघ्नेन यजुषा दक्षिणाग्नौ जुहावः अध्वर्युणा हूयमाने देवा उत्पेतुरोजसा ऋभवो नाम तपसा सोमं प्राप्ताः सहस्रशः तैरलातायुधैः सर्वे प्रमथाः सह गुह्यकाः हन्यमानादिशो भेजुरुषद्भिर्ब्रह्मतेजसा मैत्रेय उवाच भवो भवान्या निधनं प्रजापतेरसत्कृता याह्यवगम्य नारदात् स्वपार्षदसैन्यं च तदध्वरेशैर्विद्रावितं क्रोधमपारमादधे क्रुद्धः सुदष्टोष्ठपुटः स धूर्जटिर्जटान् तटिद्वन्हि सटोग्ररोचिषम् उत्कृत्य रौद्रः सहसोत्थितो हसन् गम्भीरनादो विससर्जतां भुवि ततोऽतिकायस्तनुवा स्पृशन् दिवं सहस्रबाहुर्घनरक्तसूर्यदृक् करालदंष्ट्रोज्ज्वलदग्निमूर्धजः कपालमाली विविधोद्यतायुधः तं किं करोमीति गृणन्तमाह बद्धाञ्जलिं भगवान् भूतनाथः दक्षं स यज्ञं जहि मद्भटानां त्वमग्रणी रुद्रजटांशको मे आज्ञप्त एवं कुपितेन मन्युना स देवदेवं परिचक्रमे विभुम् मेने तदात्मानमसङ्गरं हसं सहीयसान्तातसहस्सहिष्णुम् अन्वीयमानः स तु रुद्रपार्षदैर्भृशन्नदद्भिर्व्यनदत्सुभैरवम् उद्यम्य शूलं जगदन्तकान्तकं सम्प्राद्रवद्घोषणभूषणाङ्घ्रिः अथर्त्विजो यजमानः सदस्याः ककुभ्युदीच्यां प्रसमीक्ष्य रेणुम् तमः किमेतत् कुत एतद्रजो भूदिति द्विजपत्न्यश्च दध्युः वातानवान्ति न हि सन्ति दस्य वः प्राचीनबर्हिर्जीवति होग्रदण्डः गावो न काल्यन्त इदं कुतो रजो लोकोऽधुना किं प्रलयाय कल्पते प्रसूतिमिश्रास्त्रिय उद्विग्नचित्ता ऊचुर्विपाको वृजिनस्यैव तस्य यत्पश्यतीनां दुहितॄणां प्रजेशः सुतां सतीमवदध्यावनागसाम् यस्त्वन्तकाले व्युप्तजटाकलापस्वशूलसूच्यर्पितदिग्गजेन्द्रः वितत्य नृत्यत्युदितास्त्रदोर्ध्वजो रूक्षाट्टाहासस्तनयित्नुभिन्नदिक् अमर्षयित्वा तमसह्यतेजसं मन्युप्लुतं दुर्विषहं भ्रकुट्या करालदंष्ट्राभिरुदस्तभागणं स्यात् स्वस्ति किं कोपयतो विधातुः बह्वेवमुद्विग्नदृशोच्यमाने जनेन दक्षस्य मखे महात्मनः
उत्पेतुरुत्पाततमाः सहस्रशो भयावहा दिवि भूमौ च पर्यक् तावत्सरुद्रानुचरैर्मखो महान्नानाविधैर्वामनकैरुदायुधैः पिङ्गैः पिशङ्गैर्मकरोदराननैः पर्याप्लुवद्भिर्विदुरान्वरुध्यत केचिद्बभञ्जुः प्राग्वंशं पत्नीशालान् तथा परे सद आग्निध्रशालाञ्च तद्विहारं महानसम् रुरुजुर्यज्ञपात्राणि तथैकेऽग्नीननाशयन् कुण्डेष्वमूत्रयन् केचिद्बिभिदुर्वेदिमेखलाः अबाधन्तमुनीनन्ययेके पत्नीरतर्जयन् अपरे जगृहुर्देवान् प्रत्यासन्नान् पलायितान् भृगुं बबन्धमणिमान् वीरभद्रः प्रजापतिम् चण्डीशः पूषणं देवं भगन्नन्दीश्वरो ग्रहीत् सर्व एवर्त्विजो दृष्ट्वा सदस्याः सदिवौकसः तैरर्द्यमानाः सुभृशं ग्रावभिर्नैकधाद्रवन् जुह्वतस्रुवहस्तस्य श्मश्रूणि भगवान् भवः भृगोर्लुलुञ्चे सदसि यो हसत् श्मश्रुदर्शयन् भगस्य नेत्रे भगवान् पतितस्य रुषा भुवि उज्जहारसदस्थोक्ष्णा यः शपन्तमसूचयत् पूष्णश्चापातयद्दन्तान् कलिङ्गस्य यथा बलः शप्यमाने गरिमणियो हसद्दर्शयन्दतः आक्रम्योरसि दक्षस्य शितधारेण हेतिना छिन्दन्नपि तदुद्धर्तुन्नाशक्नोत्यम्बकस्तदा शस्त्रैरस्त्रान्वितैरेनमनिर्भिन्नत्वचं हरः विस्मयं परमापन्नो दध्यौ पशुपतिश्चिरम् दृष्ट्वा संज्ञपने योगं पशूनां सपतिर्मखे यजमानपशोः कस्य कायात्तेनाहरच्छिरः साधुवादस्तदा तेषां कर्म तत्तस्य शंसताम् भूतप्रेतपिशाचानामन्येषां तद्विपर्ययः जुहावैतच्छिरस्तस्य दक्षिणाग्नावमर्षितः तद्देवयजनन् दग्ध्वा प्रातिष्ठद्गुह्यकालयम् मैत्रेय उवाच अथ देवगणाः सर्वे रुद्रानीकैः पराजिताः शूलपट्टिशनिस्त्रिंशगदा परिघमुद्गरैः सञ्छिन्नभिन्नसर्वाङ्गाः सर्त्विक्सभ्याः समाकुलाः स्वयंभुवे नमस्कृत्य कार्त्स्न्येनैतन्यवेदयन् उपलभ्य पुरैवैतद्भगवानब्जसम्भवः नारायणश्च विश्वात्मा न कस्याध्वरमीयतुः तदा कर्ण्यविभुः प्राहते जीयसि कृतागसाम् क्षेमाय भूयसे भूयान्न प्रायेण बुभूषताम् अथापि यूयं कृतकिल्बिषा भवेये बर्हिषो भागभाजं परादुः प्रसादयध्वं परिशुद्धचेतसा क्षिप्रप्रसादं प्रगृहीताङ्घ्रिपद्माः आशासाना जीवितमध्वरस्य लोकः सपालः कुपितेन यस्मिन् तमाशु देवं प्रियया विहीनं क्षमापयध्वं हृदि विद्धं दुरुक्तैः नाहन्न यज्ञो न च यूयमन्ये ये देहभाजो मुनयश्च तत्त्वं विदुः प्रमाणं बलवीर्ययोर्वा तस्यात्मतन्त्रस्य क उद्विधित्सेत् स इत्थमादिश्य सुरानजस्तुतैः समन्वितः पितृभिः सप्रजेशैः ययौ स्वधिष्ण्यान्निलयं पुरद्विषः कैलासमद्रिप्रवरं प्रियं प्रभोः जन्मौषधतपो मन्त्रयोगसिद्धैर्नरेतरैः जुष्टं किन्नरगन्धर्वैरप्सरोभिर्वृतं सदा नानामणिमयैः शृङ्गैर्नानाधातुविचित्रितैः नानाद्रुमलतागुल्मैर्नानामृगगणावृतैः नानामलप्रस्रवणैर्नानाकन्दरसानुभिः रमणं विहरन्तीनां रमणैः सिद्धयोषिताम् मयूरकेकाभिरुतं मदान्धालिविमूर्च्छितम् प्लावितैरक्तकण्ठानां कूजितैश्च पतत्रिणाम्
आह्वयन्तमिवोद्धस्तैर्द्विजैः कामदुघैर्द्रुमैः व्रजन्तमिव मातङ्गैर्गृणन्तमिव निर्झरैः मन्दारैः पारिजातैश्च सरलैश्चोपशोभितम् तमालैः सालतालैश्च कोविदारासनार्जुनैः च्यूतैः कदम्बनीपैश्च नागपुन्नागचम्पकैः पाटलाशोकबकुलैः कुन्दैः कुरबकैरपि सुवर्णशतपत्रैश्च वीररेणुकजातिभिः कुब्जकैर्मल्लिकाभिश्च माधवीभिश्च मण्डितम् पनसोदुम्बराश्वत्थप्लक्षण्यग्रोधहिङ्गुभिः भूर्जैरोषधिभिः पूगैः राजपूगैश्च जम्बुभिः काश्मर्याम्रातकाम्राज्यैः प्रियालमधुकेङ्गुदैः द्रुमजातिभिरन्यैश्च राजितं वेणुकीचकैः कुमुदोत्पलकह्लारशतपत्रवनर्धिभिः नलिनीषु कलङ्कूजत्खगवृन्दोपशोभितम् मृगैः शाखामृगैः क्रोडैर्मृगेन्द्रैरुक्षशल्यकैः गवयैः शरभैर्व्याघ्रैरुरुभिर्महिषादिभिः कर्णौर्णैकपदाश्वास्यैर्निर्जुष्टं मृगनाभिभिः कदलीखण्डसमृद्धनलिनीपुलिनश्रियम् पर्यस्तन्नन्दया सत्या स्नानपुण्यतमोदया विलोक्य भूतेशगिरिं विबुधा विस्मयं ययुः ददृशुस्तत्र ते रम्यामलकान्नाम वै पुरीम् वनं सौगन्धिकं चापि तत्र तन्नाम पङ्कजम् नन्दाचालकनन्दा च सरितौ बाह्यतः पुरः तीर्थपादपदाम्भोजरजसातीव पावने ययोः सुरस्त्रियः क्षत्तरवरुह्यस्वधिष्ण्यतः क्रीडन्ति पुंसः सिञ्चन्त्यो विगाह्यरतिकर्षिताः ययोस्तत्स्नानविभ्रष्टकुचकुङ्कुमपिञ्जरम् वितृषोऽपि पिबन्त्यम्भः पाययन्तो गजागजीः तारहे ममहारत्नविमानशतसङ्कुलाम् जुष्टां पुण्यजनस्त्रीर्भियथाखं सतडिद्घनम् हित्वा यक्षेश्वरपुरीं वनं सौगन्धिकं च तत् द्रुमैः कामदुघैर्सृज्यं चित्रमाल्यफलच्छदैः रक्तकण्ठखगानीकस्वरमण्डितषट्पदम् कलहं सकुलप्रेष्ठखरदण्डजलाशयम् वनकुञ्जरसङ्घृष्टहरिचन्दनवायुना अधिपुण्यजनस्त्रीणां मुहुरुन्मथयन्मनः वैडूर्यकृतसोपानावाप्य उत्पलमालिनीः व्याप्तं किं पुरुषैर्दृष्ट्वा त आराद्ददृशुर्वटम् स योजनशतोत्सेद्धः पादो न विटपायतः पर्यग्गतामलच्छायो निर्नीडस्तापवर्जितः तस्मिन्महायोगमये मुमुक्षुशरणे सुराः ददृशुः शिवमासीनं त्यक्तामर्षमिवान्तकम् सनन्दनादिभिः सिद्धैः शान्तैः संशान्तविग्रहम् उपास्यमानं सख्या च भर्त्रा गुह्यकरक्षसाम् विद्यातपोयोगपथमास्थितं तदधीश्वरम् ध्यायन्तं विश्वसुहृदं वात्सल्याल्लोकमङ्गलम् लिङ्गं च तापसाभीष्टं भस्मदण्डजटाजिनम् अङ्गेन सन्ध्याभ्ररुचा चन्द्रलेखां च बिभ्रतम् उपविष्टं दर्भमय्यां वृस्यां ब्रह्मसनातनम् नारदाय प्रवोचन्तं पृच्छते शृण्वतां सताम् कृत्वोरौ दक्षिणे सव्यं पादपद्मं च जानुनी बाहुं प्रकोष्ठे क्षमालामासीनं तर्कमुद्रया तं ब्रह्मनिर्वाणसमाधिमास्थितं व्यपाश्रितं गिरिशं योगकक्ष्याम् सलोकपालामुनयो मनूनामाद्यं मनुं प्राञ्जलयः प्रणेमुः सतूपलभ्यागतमात्मयोनिं सुरासुरेशैरभिवन्दिताङ्घ्रिः उत्थाय चक्रे शिरसाभिवन्दनं महत्तमोर्कस्य यथैव विष्णोः
तथा परे सिद्धगणा महर्षिभिर्ये वै समन्तादनुनीललोहितम् नमस्कृतः प्राह शशाङ्कशेखरं कृतप्रणामं प्रहसन्निवात्मभूः ब्रह्मोवाच जाने त्वामीश विश्वस्य जगतो योनिबीजयोः शक्ते शिवस्य च परं यत्तद्ब्रह्म निरन्तरम् त्वमेव भगवन्नेतच्छिवशक्त्योः स्वरूपयोः विश्वं सृजसि पास्यत्सि क्रीडयोर्णपदो यथा त्वमेव धर्मार्थदुघाभिपत्तये दक्षेण सूत्रेण विसर्जिताध्वरः त्वयैव लोके वसिताश्च सेतवो यान् ब्राह्मणाः श्रद्दधते धृतव्रताः त्वं कर्मणां मङ्गलमङ्गलानां कर्तासि लोके तनुषे स्वयं फलम् अमङ्गलानां च तमिस्रमुल्बणं विपर्ययः केनचिदेव कस्यचित् न वै सतां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव भूतानि चात्मन्यपृथग्दिदृक्षतां प्रायेण रोषोऽभिभवेद्यथा पशोः पृथग्धियः कर्मदृशो दुराशयाः परोदयेनार्पितः कृद्रुजोनिशम् परान्दुरुक्तैर्वितुदन्त्यरुन्तुदास्तान्मावधीर्देव भवान् पृथग्विधान् येऽस्मिन् यदा पुष्करनाभमायया दुर्लङ्घ्यया स्पृष्टधियः पृथग्दृशः कुर्वन्ति तत्र ह्यनुकम्पया कृपान्न साधवो दैवबलात्कृताः कथम् भवान् हि पुंसः परमस्य मायया दुरन्तया स्पृष्टमतिः समस्तदृक् तया हतात्मस्वनुकर्म चेतस्वनुग्रहं कर्तुमिहार्हति प्रभो कुर्वध्वरस्योद्धरणं हतस्य भो त्वया समाप्तस्य मनोः प्रजापतेः न यत्र भागं तव भागिनो ददुः कुस्पर्धिनो येन मखो निनीयते जीवताद्यजमानोऽयं प्रपद्येताक्षिणी भगः भृगोश्मश्रूणिरोहन्तु पूष्णोदन्ताश्च पूर्ववत् देवानां भग्नगात्राणां ऋत्विजाञ्चायुधाश्मभिः भवतानुगृहीतानाम् आशुमन्योत्वनातुरम् एष ते रुद्रभागोऽस्तु यदुच्छिष्टोध्वरस्य वै यज्ञस्ते रुद्रभागेन कल्पतामद्य यज्ञहन् मैत्रेय उवाच इत्यजेनानुनीतेन भवेन परितुष्यता अभ्यधायि महाबाहो प्रहस्य श्रूयतामिति रुद्र उवाच नाघं प्रजेशबालानां वर्णयेनानुचिन्तये देवमायाभिभूतानां दण्डस्तत्र धृतो मया प्रजापतेर्दग्धशीर्ष्णो भवत्वजमुखं शिरः मित्रस्य चक्षुषे क्षेतभागं स्वं बर्हिषो भगः पूषा तु यजमानस्य दद्भिर्जक्षतु पिष्टभुक् देवाः प्रकृतसर्वाङ्गा येम उच्छेषणं ददुः बाहुभ्यामश्विनोः पूष्णो हस्ताभ्यां कृतबाहवः भवन्त्वध्वर्यवश्चान्ये बस्तश्मश्रुर्भृगुर्भवेत् मैत्रेय उवाच तदा सर्वाणि भूतानि श्रुत्वा मीढुष्टमोदितम् परितुष्टात्मभिस्तात साधु साध्वित्यथा ब्रुवन् ततो मीढ्वांसमामन्त्र्य शुनासीराः सहर्षिभिः भूयस्तद्देवयजनं समीढ्वद्वेधसो ययुः विधायकात्स्न्येन च तद्यदाह भगवान् भवः सन्दधुः कस्य कायेन सवनीयपशोः शिरः सन्धीयमाने शीर्षणि दक्षो रुद्राभिवीक्षितः सद्यः सुप्त इवोत्तस्थौ ददृशे चाग्रतो मृडम् तदा वृषध्वजद्वेषकलिलात्मा प्रजापतिः शिवावलोकादभवच्छरदभ्र इवामलः भवस्तवाय कृतधीर्नाशक्नोदनुरागतः औत्कण्ठ्यबाष्पकलया सम्परेतां सुतां स्मरन् कृच्छ्रात् संस्तभ्य च मनः प्रेम विह्वलितः सुधीः शशंस निर्व्यलीकेन भावेनेशं प्रजापतिः दक्ष उवाच
भूयाननुग्रह अहो भवता कृतो मे दण्डस्त्वया मयि धृतो यदपि प्रसह्य न ब्रह्मबन्धुषु च वां भगवन्नवज्ञातुभ्यं हरेश्च कुत एव धृतव्रतेषु विद्यातपोव्रतधरान् मुखतः स्म विप्रान् ब्रह्मात्मतां प्रथयितुं प्रथमं त्वमस्राः तद्ब्राह्मणान् परमशर्वविपत्सुपासिपालः पशूनिव विभो प्रगृहीतदण्डः योऽसौ मया विदिततत्त्वदृशा सभायां क्षिप्तो दुरुक्तिविशिखैरगणय्य तन्माम् अर्वाक्पतन्तमर्हत्तमनिन्दयैक्षदृष्ट्यार्द्रया स भगवान् स्वकृतेन तुष्येत् मैत्रेय उवाच क्षमाप्यैवं समीढ्वांसं ब्रह्मणा चानुमन्त्रितः कर्म सन्तानयामास सोपाध्यायर्त्विगग्निभिः वैष्णवं यज्ञसन्तत्यै द्विजोत्तमाः पुरोडाशन्निरवपन् वीरसंसर्गशुद्धये अध्वर्युणात्तहविषा यजमानो यजुष्पतिम् यथा विशुद्धया दध्यौ तथा प्रादुरभूद्धरिः तदा स्वप्रभया तेषां द्योतयन्त्या दिशो दश मुष्णं स्तेज उपानीतस्तार्क्ष्येण स्तोत्रनिर्जितः श्यामो हिरण्यरशनोऽर्ककिरीटजुष्टो नीलालकभ्रमरकुण्डलमण्डितास्यः कंवब्जचक्रशरचापगदासि चर्मव्यग्रैर्हिरण्मयभुजैरिव कर्णिकारः वक्षस्य धिश्रितवधूर्वनमाल्युदारः सावलोककलया रमयंश्च विश्वम् पार्श्वभ्रमद्व्यजनचामरराजहंसशुभ्रातपत्रशशिनोपरिलक्ष्यमाणः तमुपागतमालक्ष्य सर्वे सुरगणादयः प्रणेमुः सहसोत्थाय ब्रह्मेन्द्रत्र्यक्षनायकाः तत्तेजसा हतरुचः सन्न जिह्वाः ससाध्वसाः मूर्ध्नि कृताञ्जलिपुटा उपतस्थुरधोक्षजम् अप्यर्वागृत्तयो यस्य महित्वे स्वभुवादयः यथा मतिगृह्णन्ति स्म कृतानुग्रहविग्रहम् दक्षो गृहीतारहणसाधनोत्तमो यज्ञेश्वरं विश्वसृजं परं गुरुम् सुनन्दनन्दाद्यनुगैर्वृतं मुदा गृणन् प्रपेदे प्रयतः कृताञ्जलिः दक्ष उवाच शुद्धं स्वधाम्न्युपरताखिलबुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिषिध्य मायाम् तिष्ठं स्तयैव पुरुषत्वमुपेत्य तस्यामास्ते भवानपरिशुद्धमिवामनन्ति ऋत्विज ऊचुः तत्त्वन्नते वयमनञ्जनरुद्रशापात् कर्मण्यवग्रहधियो भगवन्विदामः धर्मोपलक्षणमिदं त्रिवृदध्वराख्यं ज्ञातं यदर्थमधिदैवमदस्त्वमास्थाः सदस्या ऊचुः उत्पत्त्यध्वन्यशरण उरुक्लेशदुर्गान्तकोऽग्रव्यालाकृष्टे विषयमृगतृष्णात्मगे होरुभारः द्वन्द्वश्वभ्रे खलमृगभये शोकदावेज्ञसार्थः पादौ शस्तौ शरणदकदा याति कामोपसृष्टः रुद्र उवाच तव वरदवराड्घ्रावाशिषा चानभिध्ये ह्यपि मुनिभिरसक्तैरादरेणार्हणीये यदि रचितधियं मां विद्धि लोकापविद्धं जगति न गणयेयं त्वत्परानुग्रहेण भृगुरुवाच यन्मायया गहनया पृतात्मबोधा ब्रह्मादयस्तनुभृतस्तमसि स्वपन्तः नात्माश्रितं तव विदन्त्यधुनापि तत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः नैतत्स्वरूपं भवतोऽसौ पदार्थभेदग्रहः पुरुषो यावदीक्षेत् ज्ञानस्य चार्थस्य गुणस्य चाश्रयान्मायामयाद्व्यतिरिक्तो यतस्त्वम् इन्द्र उवाच इदमच्युतविश्वभावनं वपुरानन्दकरं मनोदृशम् सुरविद्विक्षपणैरुदायुधैर्भुजदण्डैरुपपन्नमष्टभिः यज्ञपत्न्य ऊचुः यज्ञोऽयं तव यजनायकेन सृष्टो विध्वस्तः पशुपतिनाद्य दक्षकोपात् तन्नस्त्वं शवशयनाभशान्तमेधं
यज्ञात्मन्नलिनरुचादृशा पुनीः ऋषय ऊचुः अनन्वितन्ते भगवन्विचेष्टितं यदात्मना चरसि हि कर्मणाज्यसे विभूतयो यत उपसेदुरीश्वरान्न मन्यते स्वयमनुवर्तिनीं भवान् सिद्धा ऊचुः अयन्ते कथामृष्टपीयूषनद्यां मनोवारणः क्लेशदावाग्निदग्धः तृषार्तोऽवगाढो न सस्मारदावन्न निष्क्रामति ब्रह्मसम्पन्नवन्नः यजमानी उवाच स्वागतं ते प्रसीदेश तुभ्यं नमः श्रीनिवास श्रियाकान्तयात्राहिनः त्वामृते धीशनाङ्गैर्मखः शोभते शीर्षहीनः कबन्धो यथा पूरुषः लोकपाला ऊचुः दृष्टः किन्नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्दृष्ट्या दृश्यते येन विश्वम् माया ह्येषा भवदीया हि भूमन्यस्त्वं षष्ठः पञ्चभिर्भासि भूतैः योगेश्वरा ऊचुः प्रेयान्न तेऽन्योऽस्त्यमृतप्रियप्रभो विश्वात्मनीक्षेन्न पृथग्य आत्मनः अथापि भृत्येष तयोपधावतामनन्यवृत्त्यानुगृहाण जगदुद्भवस्थितिलयेषु लीलया प्रविभज्यमानगुणयात्ममायया रचितात्मभेदमतये स्वसंस्थया ह्यतिवर्तितभ्रमगुणात्मने नमः ब्रह्मोवाच नमस्ते मिततत्त्वाय धर्मादीनां च सूतये निर्गुणाय च यत्काष्ठान्नाहं वेदापरे कुतः अग्निरुवाच यत्तेजसाहं सुसमिद्धतेजा हव्यं वहाम्यध्वराज्यसिक्तं तं यज्ञियं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम् देवा ऊचुः पुरा कल्पापाये स्वकृतमुदरीकृत्य विकृतं त्वमेवाद्यस्तस्मिन् सलिल उरगेन्द्राधिशयने पुमाञ्छेषे सिर्धैहृदि विमृशिताध्यात्मपदविः स एवाद्याक्ष्णोर्नः पथि चरसि भृत्या नवसि च गन्धर्वा ऊचुः आशासानादेव मरीच्यादय एते ब्रह्मेन्द्राद्या देवगणा रुद्रपुरोगाः क्रीडाभाण्डं विश्वमिदं यस्य विभुम्नस्तस्मै नित्यन्नाथ नमस्ते करवामः विद्याधरा ऊचुः त्वन्माययार्थमभिपद्य कलेवरेऽस्मिन् कृत्वा ममाहमिति दुर्मतिरुत्पथैः स्वैः क्षिप्तोऽप्यसद्विषयलालस आत्ममोहं युष्मत्कथामृतनिषेवक उद्युदस्येत् ब्राह्मणा ऊचुः त्वं क्रतुस्त्वं हविस्त्वं हुताशस्वयं त्वं हि मन्त्राः समिद्दर्भपात्राणि च त्वं सदस्यर्त्विजो दम्पती देवता अग्निहोत्रं स्वधा सोम आज्यं पशुः त्वं पुरागां रसाया महान् सूकरो दंष्ट्रया पद्मिनीं वारणेन्द्रो यथा स्तूयमानो नदल्लीलया योगिभिर्व्युज्जहर्थत्रयी गात्रयज्ञक्रतुः सामगा ऊचुः सम्प्रसीद त्वमस्माकमाकाङ्क्षतां दर्शनन्ते परिभ्रष्टसत्कर्मणां कीर्त्यमाना नृभिः सामगीरीशते यज्ञविघ्नाः क्षयं यान्ति तस्मै नमः मैत्रेय उवाच इति दक्षः कविर्यज्ञं भद्ररुद्रावमर्शितं कीर्त्यमाने हृषीकेशे उन्निन्ये यज्ञभावने भगवान् स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं बभाष आभाष्य प्रीयमाण इवानघ श्रीभगवानुवाच अहं ब्रह्मा च सर्वश्च जगतः कारणं परम् आत्मेश्वर उपद्रष्टा स्वयं दृगविशेषणः सात्ममायामाविश्य योऽहं गुणमयीं द्विज सृजन् रक्षन् हरन् विश्वं दध्रे संज्ञाः क्रियोचिताः तस्मिन् ब्रह्मण्यद्वितीये केवले परमात्मनि देहात्मबुद्धिर्भूतानि भेदेनाज्ञोऽनुपश्यति यथा पुमान्न स्वाङ्गेषु शिरः पाण्ड्यादिषु क्वचित् पारक्यबुद्धिं कुरुत एवं भूतेषु मत्परः
त्रयाणामेकभावानां यो न पश्यति वैभिदाम् सर्वभूतात्मना ब्रह्मन् स शान्तिमधिगच्छति। मैत्रेय उवाच एवं भगवतादिष्टः प्रजापतिपतिर्हरिम् अर्चित्वा क्रतुना स्वेन देवानुभयतो यजत् रुद्रं च स्वेन भागेन ह्युपाधावत्समाहितः कर्मणोदवसानेन सोमपानितरानपि उदवस्य सहर्त्विग्भिः सस्नाववभृथं ततः तस्मा अप्यनुभावेन स्वेनैवावाप्तराधसे धर्म एव मतिं दत्त्वा त्रिदशास्ते दिवं ययुः एवं दाक्षायणी हित्वा सती पूर्वकलेवरम् जज्ञे हिमवतः क्षेत्रे मेनायामिति शुश्रुमा तमेव दयितं भूय आवृणोत्पतिमम्बिका अनन्यभावैकगतिः शक्तिः सुप्तेव पूरुषम् एतद्भगवतः शम्भोः कर्मदक्षाध्वरद्रुहः श्रुतं भागवताच्छिष्यादुद्धवान्मे बृहस्पतेः इदं रहस्यं परमीशचेष्टितं यशस्यमायुष्यमघौघमर्षणम् यो नित्यदाकर्ण्यतु कीर्तयेद्बुधो धुनोत्यघं कौरवभक्तिभावितः सतीं मेनात्मजान्तातप्राप्य जायां भवः पुनः तया मैथुनमारभ्य रेमे देवः समाश्यतम् स्ववीर्यधारणे कल्पां ज्ञात्वा जायां स धूर्जटिः उत्ससर्जाम्बरे रेतो गङ्गा जग्राह तन्नदी पीत्वान्तरजरं वह्निश्चच्छर्दशरकानने कुमारोऽभूत् ततस्तस्मै स्तनं षट्कृत्तिका ददुः षड्भिर्मुखैस्तनं पीत्वा स बालः षण्मुखोऽभवत् ततश्चक्रुः सैन्यपालं सर्वासुरभयङ्करम् मैत्रेय उवाच सनकाद्या नारदश्च रुभुर्हंसोऽरुणिर्यतिः नैते गृहान् ब्रह्मसुताः ह्यवसन्नूर्ध्वरेतसः मृषा धर्मस्य भार्यासीद्दम्भं मायाञ्च शत्रुहन् असूतमिथुनं तत्तु निरतिर्जगृहे प्रजः तयोः समभवल्लोभो निकृतिश्च महामते ताभ्यां क्रोधश्च हिंसा च दुरुक्तिश्च तयोः कलिः दुरुक्तौ कलिराधत्तभयं मृत्युञ्च तमा तयोश्च मिथुनं जज्ञे यातना निरयस्तथा एते ह्यधर्मवृक्षस्य वंशाः संसृतिहेतवः श्रेयस्कामो न सेवेत नितरामाश्रमोत्तमी सङ्ग्रहेण मया ख्यातः अनुसर्गस्तवानघ त्रिश्रुत्वैतत्पुमान् पुण्यं विधुनोत्यात्मनो मलम् अथातः कीर्तये वंशं पुण्यकीर्तेः कुरुद्वः स्वायम्भुवस्यापि मनोर्हरेरंशांशजन्मनः प्रियव्रतोत्तानपादौ शतरूपापतेः सुतौ वासुदेवस्य कलया रक्षायां जगतः स्थितौ जाये उत्तानपादस्य सुनीतिः सुरुचिस्तयोः सुरुचिः प्रेयसी पत्युर्नेतरा यत्सुतो ध्रुवः एकदा सुरुचेः पुत्रमङ्कमारोप्यलालयन् उत्तमन्नारुरुक्षन्तं ध्रुवं राजाभ्यनन्दत तथा चिकीर्षमाणं तं सपत्न्यास्तनयन् ध्रुवम् सुरुचिः शृण्वतो राज्ञः शेर्ष्यमाहाति गर्विता न वत्स नृपतेर्धिष्ण्यं भवानारोढुमर्हति न गृहीतो मया यत्त्वं कुक्षावपि नृपात्मज बालोऽसि बतनात्मानमन्यस्त्रीगर्भसम्भृतम् नूनं वेद भवान् यस्य दुर्लभेऽर्थे मनोरथः तपसाराध्यपुरुषं तस्यैवानुग्रहेण मे गर्भे त्वं साधयात्मानं यदीच्छसि नृपासनम् मैत्रेय उवाच मातुः सपत्न्याः सुदुरुक्तिविद्धश्वसन्नृषा दण्डहतो यथा हि
हित्वा मिषन्तं पितरं सन्नवाचं जगाम मातुः सरुदं सकाशम् तन्निश्वसन्तं स्फुरिताधरोष्ठं सुनीतिरुत्सङ्गमुदुह्य बालम् निशम्य तत्पुत्रमुखान्नितान्तं सा विव्यथे यद्गदितं सपत्न्या सोत्सृज्य धैर्यं विललापशोकदा वाग्निना दावलतेव बाला वाक्यं सपत्न्या स्मरति सरोजश्रिया दृशा बाष्पकलामुवाह दीर्घं श्वसन्ति वृजिनस्य पारम् अपश्यति बालकमाह बाला मामङ्गलं तातपरेषु मंस्था भुङ्क्ते जनो यत्परदुःखदस्तत् सत्यं सुरुच्याभिहितं भवान्मे यद्दुर्भगाया उदरे गृहीतः स्तन्येन वृद्धश्च विलज्जते यां भार्येति वा वोढुमिडस्पतिर्माम् आतिष्ठतत्तातविमत्सरस्त्वमुक्तं सुमात्रापि यदव्यलीकम् आराधयाधोक्षजपादपद्मं यदीच्छसे ध्यासनमुत्तमो यथा यत्पादपद्मं परिचर्य विश्वविभावनायात्तगुणाभिपत्तेः अजोध्यतिष्ठत् खलु पारमेष्ठ्यं पदञ्जितात्मा श्वसनाभिवन्द्यम् तथा मनुर्वो भगवान् पितामहोऽयमेकभक्त्या पुरुदक्षिणैर्मखैः इष्ट्वाभिपेदे दुरवापमन्यतो भौमं सुखं दिव्यमथापवर्ग्यम् तमेव वत्साश्रयभृत्यवत्सलं मुमुक्षुभिर्मृग्यपदाब्जपद्धतिम् अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व पूरुषम् नान्यं ततः पद्मपलाशलोचनाद्दुःखच्छिदन्ते मृगयामि कञ्चन यो मृग्यते हस्तगृहीतपद्मया श्रियेतरैरङ्गविमृग्यमाणया मैत्रेय उवाच एवं सञ्जल्पितं मातुराकर्ण्यार्थागमं वचः सन्नियम्यात्मनात्मानं पितुः पुरात् नारदस्तदुपाकर्ण्य ज्ञात्वा चास्य चिकीर्षितम् स्पृष्ट्वा मूर्धन्यघघ्नेन पाणिना प्राह विस्मितः अहो तेजः क्षत्रियाणां मानभङ्गममृष्यताम् बालोऽप्ययं हृदा धत्ते यत्समातुरसद्वचः नारद उवाच क्व यात्येको भवान् वत्स हित्वा स्वगृहमृद्धिमत् लक्षये त्वावमत्याङ्गसन्तप्तं स्वजनोत्थया ध्रुव उवाच किन्न ते ध्यानजातेन दृष्टं वा योगराधसा नोत्सहे सुरुचेर्वाचा समाधातुं मनः क्षतम् नारद उवाच नाधुनाप्यवमानन्ते सन्मानं चापि पुत्रक लक्षयामः कुमारस्य सक्तस्य क्रीडनादिषु विकल्पे विद्यमानेऽपि न ह्यसन्तोषहेतवः पुंसो मोहमृते भिन्ना यल्लोका निजकर्मभिः परितुष्येत्ततस्तात तावन्मात्रेण पूरुषः दैवोपसादितं यावद्वीक्ष्येश्वरगतिं बुधः थमात्रोपदिष्टेन योगेनावरुरुत्ससि यत्प्रसादात् स वै पुंसान् दुराराध्यो मतो मम मुनयः पदवीं यस्य निस्सङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना अतो निवर्ततामेष निर्बन्धस्तव निष्फलः यतिष्यति भवान् काले श्रेयसे समुपस्थिते यस्य यद्देव विहितं स तेन सुखदुःखयोः आत्मानं तोषयन् देही तमसः पारमृच्छति गुणाधिकान्मुदं लिप्सेदनुक्रोशं गुणाधमात् मैत्रीं समानादन्विच्छेन्नतापैरभिभूयते ध्रुव उवाच सोऽयं शमो भगवता सुखदुःखहतात्मनां दर्शितः कृपया पुंसान् दुर्दर्शोऽस्मद्विधैस्तु यः अथापि मे विनीतस्य क्षात्रं घोरमुपेयुषः सुरुच्या दुर्वचो बाणैर्न भिन्ने श्रयते हृदि पदं त्रिभुवनोत्कृष्टं जिगीषोः साधुवर्त्म मे
ब्रूह्यस्मत्पितृभिर्ब्रह्यन्नन्यैरप्यनधिष्ठितम् नूनं भवान् भगवतो योऽङ्गजः परमेष्ठिनः वितुदन्नटते वीणां हितार्थं जगतोऽर्कवत्। मैत्रेय उवाच इत्युदाहृतमाकर्ण्य भगवान् नारदस्तदा प्रीतः प्रत्याहतं बालं तद्वाक्यमनुकम्पया। नारद उवाच जनन्याभिहितः पन्थाः स वै निःश्रेयसस्यते भगवान् वासुदेवस्तं भज तत्प्रवणात्मना धर्मार्थकाममोक्षाख्यं य इच्छेच्छ्रेय आत्मनः एकमेव हरेस्तत्र कारणं पादसेवनम् तत्तात गच्छ भद्रन्ते यमुनायास्तटं शुचि पुण्यं मधुवनं यत्र सान्निध्यं नित्यदा हरेः स्नात्वानुसवनं तस्मिन् कालिन्द्याः सलिले शिवे कृत्वोचितानि निवसन्नात्मनः कल्पितासने प्राणायामेन त्रिवृता प्राणेन्द्रियमनोमलम् शनैर्व्युदस्याभिध्यायेन्मनसा गुरुणां गुरुम् प्रसादाभिमुखं शश्वत्प्रसन्नवदने क्षणम् सुनासं शुभ्रुवं चारुकपोलं सुन्दरं हरिम् तरुणं रमणीयाङ्गमरुणाब्जेक्षणाधरम् प्रयताश्रयणं कृष्णं शरण्यं करुणार्णवम् श्रीवत्साङ्कं घनश्यामं पुरुषं वनमालिनं शङ्खचक्रगदा पद्मैरभिव्यक्तचतुर्भुजम् किरीटिनं कुण्डलिनं केयूरवलयान्वितं कौस्तुभाभरणग्रीवं पीतकौशेयवाससम् काञ्चीकलापपर्यस्तं लसत्काञ्चननूपुरम् दर्शनीयतमं शान्तं मनोनयनवर्धनम् पद्भ्यान्नखमणिश्रेण्या विलसद्भ्यां समर्चताम् हृत्पद्मकर्णिकाधिष्ण्यमाक्रम्यात्मन्यवस्थितम् स्मयमानमभिध्यायेत्सानुरागावलोकनम् नियमेनैकभूतेन मनसा वरदर्शभम् एवं भगवतो रूपं सुभद्रं ध्यायतो मनः निर्वृत्या परया पूर्णं सम्पन्नं न निवर्तते जाप्यश्च परमो गुह्यः श्रूयतां मे नृपात्मज यं सप्तरात्रं प्रपठन् पुमान् पश्यति खेचरान्। ॐ नमो भगवते वासुदेवाय। मन्त्रेणानेन देवस्य कुर्याद्द्रव्यमयीं बुधः सपर्यां विविधैर्द्रव्यैर्देशकालविभागवित् सलिलैः शुचिभिर्माल्यैर्वन्यैर्मूलफलादिभिः शस्ताङ्कुरैः कुशैश्चार्चेत् तुलस्या प्रियया प्रभुम् लब्ध्वा द्रव्यमयीमर्चाङ्क्षित्यं वादिषु चार्चयेत् आहृतात्मा मुनिः शान्तो यतवाङ्मितवन्यभुक् स्वेच्छावतारचरितैश्चरितं निजमायया करिष्यत्युत्तमश्लोकस्तान् ध्यायेद्धृदयङ्गमान् परिचर्या भगवतो यावतीः पूर्वकल्पिताः तामन्त्रहृदयेनैव प्रयुज्यान्मन्त्रमूर्तये एवं कायेन मनसा वचसा च मनोगतः परिचर्यमाणो भगवान् भक्तिमत्परिचर्यया पुंसाममायिनां सम्यक् भजतां भाववर्धनः श्रेयो दिशत्यभिमतं यद्धर्मादिषु देहिनां विरक्तश्चेन्द्रियरतौ भक्तियोगेन भूयसा तन्निरन्तरभावेन भजेताद्धा विमुक्तये। मैत्रेय उवाच इत्युक्तस्तं परिक्रम्य प्रणम्य च नृपार्भकः ययौ मधुवनं पुण्यं हरेश्चरणचर्चितम् तपोवनं गते तस्मिन् प्रविष्टोऽन्तः पुरं मुनिः अर्हितोर्हणया राज्ञा सुखासीन उवाच तम्। नारद उवाच राजन् किं ध्यायसे दीर्घं मुखेन परिशुष्यता
किं वा नरिष्यते कामो धर्मो वार्थेन संयुतः। राजोवाच सुतो मे बालको ब्रह्मन्स्त्रैणेन करुणात्मना निर्वासितः 5 वर्षः सह मात्रा महान् कविः। अप्यनाथं वने ब्रह्मन्मा खादन्त्यर्भकं वृकाः श्रान्तं शयानं क्षुधितं परिम्लानमुखाम्बुजम्। अहो मे बत दौरात्म्यं स्त्रीजितस्योपधारय योऽङ्कं प्रेम्णा रुरुक्षन्तन्नाभ्यनन्दमसत्तमः। नारद उवाच मामाशुचस्वतनयन् देवगुप्तं विशाम्पते तत्प्रभावमविज्ञाय प्रावृन्ते यद्यशो जगत्। सुदुष्करं कर्म कृत्वा लोकपालैरपि प्रभुः एष येष्यत्यचिरतो यशो विपुलयंस्तव। मैत्रेय उवाच इति देवर्षिणा प्रोक्तं विस्रभ्य जगतीपतिः राज्यलक्ष्मीमनादृत्य पुत्रमेवान्वचिन्तयत्। तत्राभिषिक्तः प्रयतस्तामुपोष्य विभावरीम् समाहितः पर्यचरद्दृष्ट्या देशेन पूरुषम्। त्रिरात्रान्ते कपित्थबदराशनः आत्मवृत्त्यनुसारेण मासन्निन्येऽर्चयन् हरिम्। द्वितीयञ्च तथा मासं षष्ठेऽर्भको दिने तृणपर्णादिभिः शीर्णैः कृतान्नोऽभ्यर्चयद्विभुम्। तृतीयञ्चानयन्मासं नवमे हनी अभक्ष उत्तमश्लोकमुपाधावत्समाधिना। चतुर्थमपि वै मासं द्वादशे हनी वायुभक्षो जितश्वासो ध्यायन् देवमपारयत्। पञ्चमे मास्यनुप्राप्ते जितश्वासो नृपात्मजः ध्यायन् ब्रह्मपदैकेन तस्थौ स्थाणुरिवाचलः। देवाश्चक्रुस्तपो विघ्नं त्रासयन्तः स्वमायया सर्पेऽभसिंहकूष्माण्डैस्तान्नापश्यत्परं गतः। सर्वतो मन आकृष्य हृदि भूतेन्द्रियाश्रयम् ध्यायन् भगवतो रूपं नाद्राक्षीत् किञ्चनापरम्। आधारं महदादीनां प्रधानपुरुषेश्वरम् ब्रह्मधारयमाणस्य त्रयो लोकाश्च कम्पिरे। यदैकपादेन स पार्थिवार्भकस्तस्थौ तदङ्गुष्ठनिपीडिता मही ननाम तत्रार्धमिभेन्द्रधिष्ठिता तरीव सव्येतरतः पदे पदे। तस्मिन्नभिध्यायति विश्वमात्मनो द्वारन्निरुध्या सुमनन्यया धिया लोकानिरुच्छ्वासनिपीडिता भृशं स लोकपालाः शरणं ययुर्हरिम्। देवाऊचुः नैवं विदामो भगवं प्राणरोधं चराचरस्याखिलसत्त्वधाम्नः विधेहि तन्नो वृजिनाद्विमोक्षं प्राप्ता वयं त्वां शरणं शरण्यम्। श्रीभगवानुवाच मा भैष्टबालं तपसो दुरत्ययान्निवर्तयिष्ये प्रतियातस्वधाम यतो हि वः प्राणनिरोध आसीदौत्तानपादिर्मयि सङ्गतात्मा। मैत्रेय उवाच त एवमुत्सन्नभया उरुक्रमे कृतप्रणामाः प्रययुस्त्रिविष्टपम् सहस्रशीर्षापि ततो गरुत्मता मधोर्वनं भृत्य दिदृक्षया गतः। स वै धिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभम् तिरोहितं सहसैवोपलक्ष्य बहिः स्थितं तदवस्थं ददर्श। तद्दर्शनेनागतसाध्वसः क्षिताववन्दताङ्गं विनिमय्य दण्डवत् दृग्भ्यां प्रपश्यन् प्रपिबन्निवार्भकश्चुम्बन्निवास्येन भुजेन चाश्लिषन्। सतं विवक्षन्तमतद्विदं हरिर्ज्ञात्वास्य सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना पस्पर्शबालं कृपया कपोले। स वै तदैव प्रतिपद्यताङ्गिरं दैवीं परिज्ञातपरात्मनिर्णयः तद्भक्तिभावोऽभ्यगृणाद सत्वरं परिश्रितोरुश्रवसन् ध्रुवक्षितिम्।
ध्रुव उवाच योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि त्वद्दत्तया वयुनयेदमचष्टविश्वं सुप्तः प्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्यशरणं तव पादमूलं विस्मर्यते कृतधिया कथमार्तबन्धो नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्ययविमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुणपोपभोग्यमिच्छन्ति यत्स्पर्शजन्निरयेऽपि नॄणाम् या निर्वृतिस्तनुभृतान् तव पादपद्मध्यानाद्भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथमा भूत् किंवन्तकासि लुलितात् पततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताममलाशयानाम् येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिन्नेष्ये भवज्जनकथामृतपानमत्तः तेन स्मरन्त्यतितरां प्रियमीशमाद्यं स्वान् सम्पदः सुतसुहृद्गृहवित्तदारान् ये त्वब्जनाभभवदीयपदारविन्दसौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः तिर्यन्नगद्विजसरीसृपदेव दैत्यमर्त्यादिभिर्विरचितं सदसद्विशेषम् रूपं स्थविष्ठमजते महदाद्यशेषन्नातः परं परमवेद्मि न यत्र वाचः कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्तसखस्तदङ्के यन्नाभिसिन्धुरुह काञ्चनलोकपद्मगर्भे द्युमान् भगवते प्रणतोऽस्मि तस्मै त्वन्नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवांस्त्र्यधीशः ये बुद्ध्यवस्थितमखण्डितया स्वबुद्ध्या दृष्ट्वा स्थितावधिमतो व्यतिरिक्त आस्ते यस्मिन् विरुद्धगतयोऽप्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्या तद्ब्रह्म विश्वभवमेकमविश्वमाद्यम् आनन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तव पादमूलमाशिष्टयोऽनुभजतः पुरुषार्थमूर्तेः अप्येवमार्य भगवान् परिपाति दीनान् वास्रेव वत्सकमनुग्रहकातरोऽस्मान् मैत्रेय उवाच अथाभिष्टुत एवं वै सत्सङ्कल्पेन धीमता भृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत् श्रीभगवानुवाच वेदाहन्ते व्यवसितं हृदि राजन्यबालक तत्प्रयच्छामि भद्रन्ते दुरापमपि भूयसाम् नान्यैरधिष्ठितं भद्रयद्भ्राजिष्णुध्रुवक्षिति यत्र ग्रहर्क्षताराणां ज्योतिषाञ्चक्रमाहितम् मेढ्याङ्गोचक्रवत्स्थास्नु पुरस्तात् कल्पवासिनाम् धर्मोऽग्निः कश्यपः शक्रो मुनयो ये वनौकसः चरन्ति दक्षिणीकृत्य भ्रमन्तो वत्सतारकाः प्रस्थिते तु वनं पित्रा दत्ताङ्गान् धर्मसंश्रयः 36 रक्षिता व्याहतेन्द्रियः त्वद्भ्रातर्युत्तमे नष्टे मृगयायान्तु तन्मनाः अन्वेषति वनं माता दावाग्निं सा प्रवेक्ष्यति इष्ट्वा मां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सत्या अन्ते मानुस्मरिष्यसि ततो गन्तासि मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टादृशिभ्यस्त्वं यतो नावर्तते यतिः मैत्रेय उवाच इत्यर्चितः स भगवानतिसृज्यात्मनः पदम् बालस्य पश्यतो धाम जगामगरुडध्वजः सोऽपि सङ्कल्पजं विष्णोः पादसेवोपसादितम्
प्राप्य सङ्कल्पनिर्वाणन्नातिप्रीतोऽभ्यगात्पुरम्। विदुर उवाच सुदुर्लभं यत्परमं पदं हरेर्माया विनस्तच्चरणार्चनार्जितम्। लब्ध्वाप्यसिद्धार्थमिवैकजन्मना कथं स्वमात्मानममन्यतार्थवित्। मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैर्हृदि विद्धस्तु तान् स्मरन्। नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेयिवान्। ध्रुव उवाच समाधिनानेकभवेन यत्पदं विदुः सनन्दादय ऊर्ध्वरेतसः। मासैरहं षड्भिरमुष्यपादयोश्छायामुपेत्यापहतः पृथङ् मतिः। अहो बत ममानात्म्यं मन्दभाग्यस्य पश्यत। भवच्छिदः पादमूलं गत्वा याचे तदन्तवत्। मतिर्विदूषिता देवैर्यतद्भिरसहिष्णुभिः। यो नारदवचस्तथ्यन्नाग्रहेशमसत्तमः। दैवीं मायामुपाश्रित्य प्रसुप्त इव भिन्नदृक्। तप्ये द्वितीयेऽप्यसति भ्रातृभ्रातृव्यहृद्रुजा। मयैतत्प्रार्थितं व्यर्थं चिकित्सेवगतायुषी। प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनम्। भवच्छिदमयाचेऽहं भवं भाग्यविवर्जितः। तादात्म्यं यच्छतो मौढ्यान्मनो मे भिक्षितं बत। ईश्वरात् क्षीणपुण्येन पुलकानि वचाधनः। मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजोजुषस्तात भवादृशा जनाः। वाञ्छन्ति तद्दास्यमृतेऽर्थमात्मनो यदृच्छया लब्धमनः समृद्धयः। आकर्ण्यात्मजमायान्तं सम्परेत्य यथा गतम्। राजा न श्रद्दधे भद्रमभद्रस्य कुतो मम। श्रद्धाय वाक्यं देवर्षेर्हर्षवेगेन धर्षितः। वार्ताहर्तुरतिप्रीतो हारं प्रादान्महाधनम्। सदश्वं रथमारुह्य कार्तस्वरपरिष्कृतम्। ब्राह्मणैः कुलवृद्धैश्च पर्यस्तोमात्यबन्धुभिः। शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः। निश्चक्रामपुरात्तूर्णमात्मजाभीक्षणोत्सुकः। सुनीतिः सुरुचिश्चास्य महिष्यौ रुग्मभूषिते। आरुह्य शिबिके सार्धमुत्तमेनाभिजग्मतुः। तन्दृष्ट्वोपवनाभ्याश आयान्तं तरसा रथात्। अवरुह्य नृपस्तूर्णमासाद्य प्रेमविह्वलः। परिरेभेऽङ्गजन् दोर्भ्यान् दीर्घोत्कण्ठमनाश्वसन्। विश्वक्सेनाघ्रिसंस्पर्शहताशेषाघबन्धनम्। अथाजिघ्रन्मुहुर्मूर्ध्नि शान्तैर्नयनवारिभिः। स्नापयामास तनयमाप्तोद्दाममनोरथम्। अभिवन्द्य पितुः पादावाशीर्भिश्चानुमन्त्रितः। ननाम मातरौ शीर्ष्णा सत्कृतः सज्जनाग्रणीः। सुरुचिस्तं समुत्थाप्य पादावानतमर्भकम्। परिष्वज्याह जीवेति बाष्पगद्गदया गिरा। यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः। तस्मै नमन्ति भूतानि निम्नमाप इव स्वयम्। उत्तमश्च ध्रुवश्चोभावन्योन्यं प्रेमविह्वलौ। अङ्गसङ्गादुत्पुलकावस्रौघं मुहुरुहतुः। सुनीतिरस्य जननी प्राणेभ्योऽपि प्रियं सुतम्। उपगुह्य जहावाधिं यदङ्गस्पर्शनिर्वृता। पयस्तनाभ्यां शुस्रावनेत्रजैः सलिलैः शिवैः। तदाभिषिच्यमाना या वीरे वीरसुवो मुहुः। तां शशंसुर्जना राज्ञीं दिष्ट्या ते पुत्रार्तिहा। प्रतिलब्धश्चिरन्नष्टो रक्षिता मण्डलं भुवः। अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा। यदनुध्यायिनो धीरा मृत्युञ्जिज्ञुः सुदुर्जयम्। लाल्यमानं जनैरेवं ध्रुवं सभ्रातरं नृपः।
आरोप्य करिणीं हृष्टस्तूयमानो विशत्पुरम् तत्र तत्रोपसंकृप्तैर्लसन्मकरतोरणैः संवृतैः कदलीस्तम्भैः पूगपोतैश्च तद्विधैः चूतपल्लववासस्रं मुक्तादामविलम्बिभिः उपस्कृतं प्रतिद्वारमपाङ्कुम्भैः सदीपकैः प्राकारैर्गोपुराट्टालैः शातकुम्भपरिच्छदैः सर्वतोऽलङ्कृतं श्रीमद्विमानशिखरद्युभिः मृष्टचत्वररथ्यादिमार्गं चन्दनचर्चितम् लाजाक्षतैः पुष्पफलैस्तण्डुलैर्बलिभिर्युतम् ध्रुवाय पथि दृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदध्यम्बुदूर्वा पुष्पफलानि च उपजह्रुः प्रयुञ्जाना वात्सल्यादाशिषः सतीः शृण्वंस्तु वल्गुगीतानि प्राविशद्भवनं पितुः महामणिव्रातमये स तस्मिन् कशिपूत्तमे लालितो नितरां पित्रा न्यवसद्दिविदेववत् पयःफेन निभाष्यय्यादान्ता रुक्मपरिच्छदाः आसनानि महारहाणि यत्र रौग्मा उपस्कराः यत्र स्फटिककुड्येषु महामारकतेषु च मणिप्रदीपा आभान्ति ललनारत्नसंयुताः उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतैः वाप्यो वैदूर्यसोपानाः पद्मोत्पलकुमुद्वतीः हंसकारण्डबकुलैर्जुष्टाश्चक्राह्वसारसैः उत्तानपादो राजर्षिः प्रभावन्तनयस्य तम् श्रुत्वा दृष्ट्वाद्भुततमं प्रपेदे विस्मयं परम् वीक्ष्योढवयसं पुत्रं प्रकृतीनां च सम्मतम् अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवः पतिम् आत्मानं च प्रवयसमाकलय्य विशां पतिः वनं विरक्तः प्रातिष्ठत् विमृशन्नात्मनो गतिम्